गौतमशङ्कासं काश्यपेयं महादुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं ददितं गतुसाराभं क्षीरोदारणवसम्भवं नमामि सजिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भशम्भूतं विद्युत्कान्तिं समप्रभं कुमारं शक्तिहस्तं तमङ्गलं प्रणमाम्यहं प्रियं गुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतां तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि सरस्वतीं हिमकुञ्जमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं बलिपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दिनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।